नमः संस्कृताय सर्वेषां हार्दं स्वागतम्। अधुना वयं वैयाकरणसिद्धान्तकौमुद्याः कारकप्रकरणे तृतीया विभक्तौ प्रथमं सूत्रं स्वतन्त्रः कर्ता तदनु साधकतमं करणम् इति सूत्रद्वयं पठामः। कृपया पुस्तकं पश्यन्तु। तर्हि प्रथमं सूत्रमस्ति स्वतन्त्रः कर्ता। अस्य सूत्रस्य पदच्छेदः। स्वतन्त्रः इति एकं पदं, कर्ता इति अपरं पदम्। स्वतन्त्रः कः? कर्ता। तर्हि अत्र स्वतन्त्रः इति प्रथमा विभक्तिः एकवचनं, कर्ता अपि प्रथमा विभक्तिः एकवचनम् अस्ति। इदानीं स्वतन्त्रः, स्वस्य तन्त्रः स्वतन्त्रः, स्वेन तन्त्रः स्वतन्त्रः, यः परतन्त्रः नास्ति। इदानीं भारतं स्वतन्त्रदेशः अस्ति। पूर्वं यदा अस्माकं स्वतन्त्रता नासीत्, आङ्ग्लजनैः एषः भारतदेशः परतन्त्रः आसीत्, आङ्ग्लजनैः शासितः आसीत्। अतः तदानीं देशः परतन्त्रः आसीत्। इदानीं भारतदेशः स्वतन्त्रः अस्ति। तर्हि स्वतन्त्रः कः? कर्ता, परन्तु कुत्र? क्रियायां। तत्र सूत्रस्य वृत्तौ लिखितमस्ति, पश्यतु। क्रियायां स्वातन्त्र्येण विवक्षितः अर्थः कर्ता स्यात्। कर्तृसंज्ञाविधायकं सूत्रम्। तर्हि कर्तृसंज्ञाविधायकं सूत्रं किं? स्वतन्त्रः कर्ता। क्रियायां यत्र क्रियायाः प्रयोगः भवति तदानीं तस्यां क्रियायां स्वातन्त्र्येण, स्वतन्त्रतया, प्राधान्येन यः अर्थः विवक्षते, विवक्षितः यः अर्थः, सः कः भविष्यति? कर्ता भविष्यति। इदानीं पश्यतु, पठति। पठति एका क्रिया अस्ति। पठति श्रवणमात्रेण झटिति मनसि एकः प्रश्नः आगच्छति। कः पठति? आगच्छति वा न वा? कः पठति, का पठति इति प्रश्नः आगच्छति। तर्हि तत्र कस्य विवक्षा भवति? कर्तुः विवक्षा भवति। बालकः पठति। तर्हि इदानीं पठनक्रिया सम्पादने पठनस्य यत् फलं, तत् फलं कस्मै प्राप्यते? कः प्राप्नोति तत् फलं? बालकः प्राप्नोति। तर्हि अस्याः क्रियायाः व्यापारस्य वा यत् फलम् अस्ति तत् फलं भुङ्क्ते, नाम तस्य फलस्य भोक्ता कर्ता अस्ति। क्रियां करोति यः सः कर्ता। इदानीं पठति, किं पठति, केन पठति, कथं पठति, कदा पठति, किमर्थं पठति, कुत्र पठति इत्यादयः प्रश्नाः अनन्तरं। प्रथमः प्रश्नः कः पठति? इदानीं पचति अस्ति। पचति, डुपचस् धातु अस्ति, डुपचस् पाके। तर्हि पच् धातोः अर्थः कः? विक्लीति अनुकूल व्यापार विशेषः। यदा वयं तण्डुलं स्थापयामः, तण्डुलं यथा अस्ति तथैव तिष्ठति वा? तण्डुलः न भवति खलु, किञ्चित् तत्र विकृतिः भवति, विक्लीतिः भवति। तर्हि पाकक्रियायाः व्यापारस्य अर्थः कः? विक्लीति अनुकूल व्यापारः। परन्तु तण्डुलः पचति वा? स्वयं तण्डुलः पचति, यद्यपि तत्र विक्लीतिः भवति, परन्तु पचति। कः पचति इति प्रश्ने वयं तण्डुलः पचति इति वदामः वा? न। तत्र अतिव्याप्तिवारणाय अत्र देवदत्तः पचति। देवदत्तः तण्डुलैः पचति। देवदत्तः तण्डुलैः किं पचति? देवदत्तः तण्डुलैः ओदनं पचति। यदि अकथितं च सूत्रम् उपयुञ्ज्महे तर्हि अत्र देवदत्तः तण्डुलान् ओदनं पचति इति भवति। तर्हि अस्य सूत्रस्य कः अर्थः? स्वतन्त्रः कर्ता इति सूत्रस्य
कार्यं किं कर्तृसंज्ञाविधानम् तर्हि कर्तृसंज्ञाविधायकं सूत्रं भवति स्वतन्त्रः कर्ता क्रियायां कुत्र वदति कुत्र स्वतन्त्रः क्रियायां यः स्वतन्त्रः भवति क्रियायां स्वातन्त्र्येण स्वतन्त्रतया प्राधान्येन वा यः अर्थः विवक्षितः भवति यः अर्थः आगच्छति सः कः कर्ता इति वक्तव्यः। तर्हि बालकः पठति नायिका नृत्यति रमा गायति प्रत्येकमपि वाक्ये क्रिया तु अस्ति परन्तु यः क्रियां करोति कः गायति का नृत्यति कः पठति कः लिखति तर्हि अस्माकं विवक्षा का कर्तुः विवक्षा भवति स्वतन्त्रतया विवक्षितः अर्थः कर्ता इति उच्यते। तर्हि एवं क्रमेण स्वतन्त्रः कः कर्ता स्वतन्त्रः इदानीं कर्ता यदा स्वतन्त्रः भवति इदानीं लिखति अस्ति पश्यतु बालकः लिखति बालकः स्वतन्त्रः अस्ति परन्तु लेखन्या लिखति सुधाखण्डेन लिखति श्लोकं लिखति पुस्तकम् अथवा गीतं लिखति कथां लिखति एतत् सर्वं परतन्त्र कर्तुः अधीने कर्तुः इच्छा भवति चेत् इदानीं बालकः लिखति बालकः लिखति लिखति इति श्रवणमात्रेण प्रश्नः भवति कः लिखति बालकः लिखति बालकः कर्ता लिखति क्रिया क्रियायां स्वातन्त्र्येण स्वतन्त्ररूपेण यः अर्थः विवक्षितः सः कः कर्ता तर्हि बालकस्य कर्तृसंज्ञा कर्तरि प्रथमा विभक्ति भवति बालकः लिखति इदानीं बालकः कथां लिखति बालकः गीतं लिखति बालकः श्लोकं लिखति बालकः मन्त्रं लिखति किमपि एतत् सर्वं कर्तुः अधीने अस्ति बालकस्य इच्छा यदि सः श्लोकं लेखितुम् इच्छति श्लोकं लिखति गीतं लिखति मन्त्रं लिखति कथां लिखति कवितां लिखति काव्यं लिखति तर्हि तस्य अधीने तर्हि स्वतन्त्रः कः कर्ता एतत् सर्वं परतन्त्रं भवति तर्हि नाम स्वतन्त्रः न भवति इति अर्थः तर्हि क्रियायां स्वातन्त्र्येण यः अर्थः विवक्षितः भवति सः कः कर्ता इति उच्यते। इदानीं तृतीया विभक्तौ प्रमुखं सूत्रं करणकारकं भवति खलु करणसंज्ञा कर्तृसंज्ञाविधायकसूत्रं स्वतन्त्रः कर्ता कर्तृसंज्ञा विधीयते साधकतमं करणम् इति अन्यत् एकं सूत्रमस्ति साधकतमम् इति एकं पदं करणम् इति एकं पदं साधकतमम् इति प्रथमा एकवचनं करणम् अपि प्रथमा एकवचनं साधकतमं किं भवति करणं भवति तर्हि सूत्रस्य वृत्तिः वृत्तौ किं लिखितं भट्टोजिदीक्षित महोदयेन पश्यतु क्रियासिद्धौ इतः पूर्वं क्रियायाम् आसीत् अत्र वदति क्रियासिद्धौ इदानीं कर्ता क्रियां करोति क्रियासिद्धिनिमित्तं क्रियासिद्धौ प्रकृष्टोपकारकं करणसंज्ञं स्यात् क्रियासिद्धौ प्रकृष्ट उपकारकं किं भवेत् करणसंज्ञं स्यात् इति वदति तर्हि साधकतमं करणम् इति करणसंज्ञाविधायकं सूत्रम् एतत् सूत्रं करणसंज्ञां करोति वयं तु जानीमः या संज्ञा सा फलवती इदानीं करणसंज्ञायाः फलं तृतीया विभक्ति भविष्यति यत्र करणसंज्ञा तत्र तृतीया कर्तृकरणयोः तृतीया इदानीं बालकः कर्ता लिखति क्रिया श्लोकं कर्म बालकः लिखति बालकः कर्ता लिखति क्रिया लेखनक्रियायाः संपादने मुख्य भूमिका कर्तुः बालकस्य अस्ति इदानीं बालकः कर्ता लेखनक्रिया द्वारा किम् इच्छति
कर्तुरीप्सिततमं कर्म। तर्हि अत्र द्वितीय श्लोकम् एतत् कर्म, कर्ता कर्म क्रिया। इदानीं प्रश्नः आगच्छति, बालकः केन श्लोकं लिखति? लेखनक्रिया निमित्तं किम् आवश्यकं? सुधाखण्डः वा लेखनी वा किं? बालकः सुधाखण्डेन, सुधाखण्डः अस्ति, बालकस्य पार्श्वे सुधाखण्डः अस्ति, सुधाखण्डः एषः सुधाखण्डः। लेखनी नास्ति, कृष्णफलके बालकः श्लोकं लिखति। इदानीं बालकः केन केन श्लोकं लिखति? अत्र लेखनक्रिया निमित्तं लेखनक्रियायाः सिद्धौ प्रकृष्ट उपकारकं किम्? इदानीं कृष्णफलकम् अस्ति, सुधाखण्डः अस्ति, लेखनक्रिया निमित्तं कृष्णफलकम् अपि आवश्यकं, सुधाखण्डः अपि आवश्यकं, परन्तु प्रकृष्ट उपकारकं किं? कस्य अधिक आवश्यकता अस्ति? सुधाखण्डस्य। कृष्णफलकं नास्ति चेत् सः अधः भूमौ लेखितुं शक्नोति, कुत्रचित् भित्त्यां लेखितुं शक्नोति, परन्तु सुधाखण्डः नास्ति, कथं लेखिष्यति? तर्हि सुधाखण्डः प्रकृष्ट उपकारकं भवति। उपकारकं यत् भवति तत्तु साधकं, परन्तु प्रकृष्ट उपकारकं साधकतमम्, उपकारकेषु अन्यतमम्। अत्र तमः प्रत्ययः अस्ति। तर्हि तमः प्रत्ययः कुत्र भवति? बहुषु एकस्य ग्रहणं, यथा पर्वतेषु उच्चतमः हिमालयः, तम अद्य अस्ति। छात्रेषु श्रेष्ठतमः रामः, कवीषु श्रेष्ठतमः कः? कालिदासः। तम प्रत्यय, तर्हि अत्र साधकतमं, यतोहि करणं नपुंसकलिङ्गे, साधकतमं नाम साधकेषु अपि प्रकृष्टम् अन्यतमं साधकतमं किं? करणं। तर्हि अत्र सुधाखण्डः लेखनक्रिया सिद्धौ उपकारकम् अस्ति, कृष्णफलकमपि उपकारकम् अस्ति, परन्तु सुधाखण्डः प्रकृष्ट उपकारकम् अस्ति, साधकतमम् अस्ति। तर्हि अस्य का संज्ञा भविष्यति? करणसंज्ञा। यदि करणसंज्ञा भवति तर्हि करण कर्तृकरणयोः तृतीया इति अग्रे आगच्छति, इतः परं सूत्रं। करणसंज्ञा परं वयं किं कुर्मः? विभक्ति योजनं कुर्मः। यत्र करणसंज्ञा तत्र का विभक्ति? तृतीया विभक्ति। तर्हि सुधाखण्डेन, सुधाखण्डशब्दस्य सुधाखण्डेन, बालकः सुधाखण्डेन श्लोकं लिखति। इदानीं हस्तः अस्ति, शिक्षकः ताडयति, छात्रः दुष्टः भवति, छात्रम् आह्वयति, अरे छात्र आगच्छतु, शिक्षकः ताडयति, हस्तेन ताडयति, कं? छात्रं। शिक्षकः छात्रं ताडयति, केन? हस्तेन। अत्र दण्डः नास्ति, कथं ताडयति शिक्षकः? हस्तेन ताडयति। तर्हि ताडनक्रिया सिद्धौ प्रकृष्ट उपकारकं किमस्ति इदानीं? हस्तः। प्रत्येकमपि क्रियायाः सिद्धिनिमित्तं यस्य प्रकृष्ट उपकारकं नाम यत् प्रकृष्ट उपकारकं भवति तस्य का संज्ञा? करणसंज्ञा। केन सूत्रेण? साधकतमं करणम् इति सूत्रेण। यदि करणसंज्ञा भवति करणसंज्ञायाः फलं तृतीया विभक्तिः। तथैव माता, माता माता मुखेन वदति, गायिका मुखेन गायति, शिक्षकः दण्डेन ताडयति, छात्रः चमसेन पायसं खादति। पायसं खादति इति क्रिया, परन्तु पायसं खादितुम् आवश्यकता कस्य अस्ति? चमसस्य। तर्हि चमसः साधकतमं भवति। साधकतमं किं? करणं। यदि करणं भवति का विभक्ति भविष्यति? तृतीया विभक्ति। अत्र सूत्रस्य वृत्तौ एकः आक्षेपः आगच्छति। वयं जानीमः सूत्रेषु आक्षेपाः भवन्ति। यदा भट्टोजिदीक्षितमहोदयाः पाठयन्तः आसन् तथा मम गुरवः वदन्ति स्म, यदा ते पाठयन्तः आसन् तेषां सम्मुखे तेषाम्
आश्रमे बटवः नाम ये शिष्याः आसन्, ब्रह्मचारिणः आसन्, पठितुं व्याकरणं पठितुम् उपविष्टाः आसन्। पाठनसमये छात्रेषु ये ये प्रश्नाः आयान्ति स्म तेषां प्रश्नानाम् अत्र उद्धरणं कृतमस्ति भट्टोजिदीक्षितमहोदयेन। तर्हि अत्र आक्षेपत्वेन वयं स्वीकुर्मः। अत्र आक्षेपः कः? तमग्रहणं किं? सूत्रे तमप् किमर्थं? केवलं साधकं करणम् इति भवतु। केवलं साधकं करणं भवतु। साधकतमं किमर्थं? का आवश्यकता तमप् इत्यस्य? तर्हि यत्र साधकं भवति प्रत्येकं साधके अपि करणसंज्ञा भविष्यति। तर्हि तत्र वदति समाधानम्, आक्षेपस्य समाधानं किं? गङ्गायां घोषः। प्रसिद्धम् उदाहरणम्। घोषः अस्ति, घोषः अस्ति। घोषः नाम ग्रामः। घोषः इत्युक्ते ग्रामः, सवरपल्ली इति वदामः। तर्हि ग्रामः घोषः कुत्र अस्ति? गङ्गायाम्। अत्र सप्तमी। घोषस्य आधारः अस्ति। यद्यपि अत्र साधकं सम्भवति परन्तु साधकतमं नास्ति। यदि तमग्रहणं न कुर्मः कारकस्य अधिकारः चलति। तर्हि तत्र सप्तमी विभक्तिः यत्र भवति आधार अधिकरणं पुनः सप्तम्यधिकरणे च इत्यत्रापि करणसंज्ञा भविष्यति। पुनः तत्रापि तृतीया कदाचित् भवेत्। अतः पुनः महासंज्ञा क्रियते साधकतमं करणम् इति। केवलं करणसंज्ञानिमित्तं तमं ग्रहणं कृतम्। इदानीं पश्यतु, बालकः अस्ति, उपविशति। बालकः उपविशति। बालकः कुत्र उपविशति? बालकः कुत्र उपविशति? आसन्दे उपविशति। तर्हि आसन्दः उपवेशनक्रियासिद्धौ आसन्दस्य अपि उपकारकत्वं सम्भवति। उपकरोति, आसन्दः अपि उपकरोति, परन्तु तत्र साधकतमं नास्ति। यदि साधकतमं न भवति करणं न भवति। तत्र उपवेशनक्रियानिमित्तं यद्यपि आसन्दस्य आवश्यकता वर्तते परन्तु आसन्दे उपवेष्टुम् आसन्दस्य साधकतमम् इति न भवति। आसन्दः साधकतमं न भवति। तेन कारणेन आसन्दः इत्यत्र आधारः भवति, न तु साधकतम करणत्वं न सम्भवति। तर्हि तमपग्रहणं करणेन अत्र तृतीया विभक्तिः नाम केवलं करणसंज्ञा कुत्र भविष्यति? यत्र साधकतमं भवति। सामान्यतया साधकं यत्र भवति तत्र न भवति। आधारेषु अपि तस्य ग्रहणं न भवेत् इति हेतोः सूत्रे भगवता पाणिनिना तमग्रहणं कृतम् अस्ति। वस्तुतः अत्र विचारः अपि महान् अस्ति। वयम् इदानीं प्रारम्भिकस्तरे स्मः। कदाचित् भाष्येषु एतस्य स्पष्टता वर्तते। अहं कदाचित् भवद्भ्यः वदिष्यामि। यदि जिज्ञासा अस्ति तर्हि अहम् अवश्यं सूचयिष्यामि। गङ्गायां घोषः तु वयं साहित्यशास्त्रे पठामः। तत्र गङ्गातटे घोषः, गङ्गाप्रवाहे घोषः, तत्र अभिधा लक्षणा व्यञ्जना इति वाच्यार्थ लक्ष्यार्थ व्यङ्ग्यार्थ इति विचारः बहुधा वर्तते। परन्तु तत्र वयं न गच्छामः। सामान्यतया साधकतमं यद्भवति तत् करणं। यदि करणं तस्य तृतीया विभक्ति भवति। तर्हि यत्र यत्र साधकतमं तत्र तत्र करणसंज्ञा, यत्र करणसंज्ञा जाता तदनन्तरं तृतीया विभक्तिः विधातव्या। एवं क्रमेण अधुना वयं स्वतन्त्रः कर्ता तथा साधकतमं करणम् इति सूत्रद्वयं पठितवन्तः। यदि स्पष्टता अस्ति तर्हि कानिचन वाक्यानि निर्मान्तु। वाक्यानि स्वयं प्रेषयन्तु, विलिख्य मम कृते प्रेषयन्तु, अहं परिशीलयामि। यदि चिन्तयन्ति एतद् अन्येभ्यः अपि उपकाराय अस्ति कृपया अन्यत्रापि प्रेषयन्तु। अस्तु तर्हि वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।